गच्छामि। सरस्वती नमः। सर्वेषां स्वागतम्। नवरात्रकारणतः स्यात् प्रायः जनाः अपि केचन न्यूनाः दृश्यन्ते। अस्तु, वयं पुनः स्मरणं कुर्मः। 30 श्लोकान् पठितवन्तः ह्यः। अद्य तदुत्तरं तदग्रे पठिष्यामः। अग्रिम श्लोकतः वयम् आरम्भं कुर्मः इदानीं। दानेन पाणिर्न तु कङ्कणेन, स्नानेन शुद्धिर्न तु चन्दनेन, मानेन तृप्तिर्न तु भोजनेन, ज्ञानेन मुक्तिर्न तु मुण्डनेन। कुत्र कुत्र कथं तृप्तिः भवति इति अस्मिन् श्लोके निरूपितमस्ति। दानेन पाणिः, अत्र बहु विस्तरेण न गम्यते, यः एव किञ्चित् भावार्थं दृष्ट्वा अग्रे गच्छामः। दानेन पाणिः न तु कङ्कणेन शोभते इति अत्र अन्वये भावार्थे च लिखितमस्ति। केवलं हस्तयो कङ्कणधारणेन हस्तस्य वास्तविकशोभा न, अपि तु दानकर्मणा दानं कृतं चेदेव हस्तः शोभते। नाम दानस्य महत्वम् अत्र उक्तमस्ति। तथैव शरीरे चन्दनं लेपयामः चेत् शुद्धं भवति इति नास्ति, स्नानेन शुद्धिः भवति। एवमेव मानेन, मानं नाम अत्र गौरवमिति, तेन तृप्तिः भवति, गौरवप्राप्त्या तृप्तिः भवति, केवलं भोजनेन इति न। यत्र गौरवं नास्ति तत्र भुक्त्वा किं प्रयोजनम्। अतः गौरवम् अत्यन्तं प्रमुखं पात्रम् आवहति। एवमेव मुण्डनेन तत् कुर्वन्ति, तेन मुक्तिः न, अपि तु ज्ञानसम्पादनम्। अतः अत्र ज्ञानसम्पादनस्य महत्वं निरूपितं। ज्ञानसम्पादनेन मोक्षप्राप्तिः भवति इति। अग्रे गच्छामः। क्रियापदं कुत्रापि न उक्तं तत्र। 32 दुर्जन परिहर्तव्यो विद्यया अलङ्कृतोऽपि सन् मणिना भूषितः सर्पः किमसौ न भयङ्करः। अत्र दुर्जनस्य दूरे स्थापनम् इति विषयः निरूपितः अस्मिन् श्लोके। दुर्जनः सः यावद्वा एतद् भवतु, सः दूरे स्थापनीयः। दुर्जनः परिहर्तव्यः। वयं किं वदामः, अवाಯ್ಡ್ कुर्मः इति वदामः खलु, तथा परिहर्तव्यः। कथं, कीदृशः दुर्जनः इत्युक्ते विद्यया अलङ्कृतः अपि सन्, यद्यपि तस्मिन् दुर्जने विद्या अस्ति, विद्यया अलङ्कृतः अस्ति, सः भूषितः अस्ति, तथापि दुर्जनत्वात् तस्मिन् दुष्टगुणाः सन्ति इति कारणतः सः पार्श्वे स्थापनीयः, दूरे स्थापनीयः, अतः एव परिहर्तव्यः इत्युक्तम्। विद्यया अलङ्कृतः अपि दुर्जनः परिहर्तव्यः। कथमिव इत्युक्ते एकम् उदाहरणं। मणिना भूषितः असौ सर्पः किं न भयङ्करः? सर्पः अस्ति, सुन्दरं तस्य मणिभिः अलङ्कारः कृतः अस्ति, तथापि स तु सर्पः एव, विषमेव वमति सः, न तु मधु। अतः सर्पः यथा दूरे स्थाप्यते तथा दुर्जनः दूरे स्थापनीयः। अतः दुर्जनस्य सादृश्यं कुत्र उक्तं? सर्पे उक्तं। सर्पः यथा दुष्टताम् आचरति तथैव दुर्जनः अपि तद्वत्, तदर्थं दुर्जनः दूरे संस्थापनीयः इति उक्तमत्र। तदेव लिखितमस्ति भावार्थे। दुर्जनः इति कारणात् सः दूरे स्थापनीयः। मणिना अलङ्कृतः अपि सर्पः भयजनकः एव खलु। यथा सर्पः दूरे स्थाप्यते अथवा सर्पात् वयं दूरे तिष्ठामः, तद्वत् एषः दुर्जनः दूरे स्थापनीयः। पुनः अग्रिमश्लोकेऽपि किञ्चित् दुर्जनस्यैव विषयः आगतः अस्ति। दुर्जनः प्रियवादी च नैतद्विश्वासकारणं, मधु तिष्ठति जिह्वाग्रे हृदये च हलाहलम्। यः दुर्जनः अस्ति, प्रियवादी च अस्ति, प्रियं वदति इति प्रियवादी, एतद् विश्वासकारणं न एतत् विश्वासकारणं, तेषु विश्वासः कर्तुं न शक्यः, यतः तेषां जिह्वाग्रे मधु तिष्ठति, हृदये तु हलाहलं विषमेव भवति। पुरतः अत्यन्तं प्रियं भाषन्ते, किन्तु हृदये विषं भवति। अतः तत्र
दुर्जनः विश्वासकारणीभूतः न भवति। यः प्रियं वदति यः दुर्जनश्च भवति विश्वासकारणं न। यतः यद्यपि मधुरं वचनं वदति किन्तु हृदये तस्य हलाहलं भवति, विषं भवति। इत्युक्ते अहितम् आचरति। पुरतः सम्यक् उक्त्वा पृष्ठतः सः अहितम् आचरति इति अत्र तात्पर्यम्। तदेव प्रियवादी दुर्जनः नितरां विश्वासयोग्यः न। यतः तस्य वचनेषु माधुर्यं भवति किन्तु अन्तरङ्गे विषमेव भवति इति अत्र दुर्जननिन्दा उक्ता अस्मिन् श्लोके। अग्रे गच्छामः। दुर्लभं प्राकृतं मित्रं दुर्लभं क्षेमकृत्सुतः दुर्लभा सदृशी भार्या दुर्लभः स्वजन प्रियः इति। एतत् नाम चत्वारः विषयाः अत्र उक्ताः सन्ति। सहज प्राकृतम् इत्युक्ते सहजं, न्याचुरल् इति यद् वदामः तथा सहजतया तद्, क्षम्यताम्, सहजः सुहृत् नाम मित्रं। सुहृत् इति पदं चेत् भिन्न अन्तं भवति। तत्र सुहृत् सुहृदौ सुहृदः इति भवति। मित्रम् इत्यस्य पर्यायपदं किञ्चन लिखितमस्ति अत्र। उत्तमः सुहृत् कष्टेन एव प्राप्यते, अतः दुर्लभम् इत्युक्तम् अस्ति। सर्वे तथा आत्मीयमित्राणि भवन्ति वा इति पृष्टे सति एवम् उत्तरं भवति। दुर्लभं मित्रं, प्राकृतं मित्रं दुर्लभं, क्षेमकृत् सुतः दुर्लभः। सदा पितुः क्षेममेव यः चिन्तयति तादृशस्य पुत्रस्य प्राप्तिः क्लेशाय। अपि च सर्वप्रकारेण अपि पत्युः अनुरूपायाः भार्यायाः प्राप्तिः अपि दुर्लभा। यतः अनुरूपं नाम मैचिंग इति वदामः खलु, योग्यं तस्य। तथा एवमेव एतद्विषये उक्तं, यथा भार्यायाः पत्युः अनुरूपा भार्या तथैव भार्यायाः अनुरूपः पतिः अपि स्यादेव, भवितव्यं। तथा अत्र तु भार्यायाः विषये उक्तमस्ति, दुर्लभा सदृशी भार्या दुर्लभा। तथैव स्वजनः प्रियः, प्रियस्य स्वजनस्य प्राप्तिः अपि दुर्लभा। अतः अस्मिन् काले कस्मिन् कुत्र विश्वासः करणीयः इति न ज्ञायते। एवम् एतत् सर्वं दुर्लभम्। अस्माकं पूर्वजन्मनः सुकृतम् अस्ति चेत् सर्वं सम्यक् प्राप्यते इति वयं विश्वसितुं शक्नुमः। अग्रे गच्छामः। दृष्टिपूतं न्यसेत् पादं वस्त्रपूतं जलं पिबेत् सत्यपूतां वदेद् वाचं मनःपूतं समाचरेत्। अत्र न्यसेत् पिबेत् वदेत् समाचरेत् इति एवं विधिलिङ्ग् प्रयोगः अस्ति। पादं दृष्टिपूतं न्यसेत् स्थापयेत् इति। पूतं नाम पवित्रं शुद्धम् इत्यर्थः। चलनसमये सूक्ष्मं परिशील्य पदं निक्षिपेत्। यथा मध्ये मार्गमध्ये यत्किमपि स्यात्, वाहनं स्यात्, शिलाखण्डः स्यात् इति एवं चलनसमये इति। अन्यत्रापि अन्वयः भवितुमर्हति कार्यकरणे समये इति, तदपि अग्रे तद् अस्ति एव, चिन्तनं विचिन्त्य कर्तव्यम् इति। एवं सम्यक् विचिन्त्य कार्यं कर्तव्यम् इत्यपि वक्तुं शक्यम् इति अत्र लिखितमस्ति। परन्तु अत्र साक्षात् वाच्यार्थः इति वदामः। वाच्यार्थः इत्युक्ते तेन पदेन यः अर्थः साक्षात् भवति सः वाच्यार्थः इत्युच्यते। काव्यग्रन्थेषु एवं भवति, वाच्यार्थः व्यङ्ग्यार्थः इति। एवं सः अर्थः तु चलनसमये गमनसमये इत्येव अर्थः भवति अत्र। तथा करणीयं, सम्यक् विचिन्त्य पादः स्थापनीयः। वस्त्रेण जलं शुद्धीकृत्य पातव्यं। तस्मिन् काले एवमासीत्, इदानीं तु फिल्टर् अक्वागार्ड् सर्वमस्ति, वाटर् प्यूरिफै सर्वं भवति। तथा शुद्धीकृत्य पातव्यम्। अस्माकं वचनं सदा सत्ययुक्तं स्यात्। सत्यपूतां वदेत् वाचं। पूताम् इत्युक्ते पवित्रम्। एवं च मनःपूतं समाचरेत्। पवित्रमनसा आचरणं कर्तव्यं। पवित्रमनः अपवित्रमनः इत्युक्ते किम् इत्युक्ते अत्र पूर्णमनसा इति तात्पर्यं। यत्किमपि कार्यं कुर्याम, अत एव वदन्ति ज्येष्ठाः, यत्किमपि कार्यं कुर्याम तत् श्रद्धया करणीयम् इति। भक्तिः श्रद्धा भवेत् तत्र।
एवं कश्चन माम् आदिष्टवान् मया करणीयं मम ड्यूटी इति एवं मनसा न करणीयं श्रद्धया अत एव पूर्णमनसा इत्युक्तम् अत्र पवित्रमनसा इत्यस्य मनःपूतं समाचरेत् यत्किमपि लघुकार्यं स्यात् तत् एवं श्रद्धया पूर्णमनसा कर्तव्यं तदा फलं भवति इति अस्य तात्पर्यम्। अग्रिमश्लोकः दैवे तीर्थे द्विजे मन्त्रे दैवज्ञे भेषजे गुरौ यादृशी भावना यस्य सिद्धिर्भवति तादृशी। एतद्विषये प्रायः उक्तं स्यात् विवरणसमये यद्भावं तद्भवति इति वदामः। कदाचित् अस्माकं मनः अहितमेव नेगेटिव् एवं चिन्तयति किमपि अनारोग्यं स्यात् अन्यत् किमपि स्यात् एवं भवेत् वा एवं भीतिः अतः यद्भावं तद्भवति इति यथा अशुभं चिन्तयामः अशुभमेव भवति अतः सर्वदा शुभमेव उत्तममेव चिन्तनीयम् इति एवं ज्येष्ठाः अस्मान् उपदिशन्ति। अतः अत्र दैवे तीर्थे द्विजे तीर्थं नाम पवित्रस्थानम् अथवा यत् तीर्थं पिबामः तदपि भवितुम् अर्हति। मन्त्रे दैवज्ञे भेषजे गुरौ एवं यस्य यादृशी भावना भवति यस्य जनस्य यादृशी भावना सः यथा चिन्तयति तदनुगुणं तस्य फलं सः प्राप्नोति तदनुगुणं तस्य सिद्धिः भवति इति। अत एव यद्भावं तद्भवति इति यथा चिन्तयामः तथा भवति इति एवं तदनुगुणं सिद्धिः भवति। अग्रे गच्छामः। धनधान्यप्रयोगेषु विद्यासङ्ग्रहणेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। कः सुखी भवति इत्यर्थेऽत्र यः तत्र लज्जां संकोचं त्यक्तवान् कुत्र आहारे व्यवहारे इत्यादि विषयाः अत्र निरूपिताः सन्ति। धनस्य धान्यस्य च यन्तु प्राचीनकालः तदा धनं तु अस्ति एव वाणिज्यम् अथवा कृषिकः धान्यं करोति धान्यं वर्धयति अतः तस्य आदानं प्रदानं सर्वं भवति एव धान्यस्यापि। इदानीं तु तद् धान्य आदानं प्रदानं कुत्र सामान्यतः कृषिकेषु एव अन्वेति तदा बहूनाम् आसीत्। अतः प्रदानं नाम दानम् आदानं नाम स्वीकरणम् आदानप्रदानविषये विद्यासम्पादने आहारे व्यवहारे च यः लज्जां त्यजति सः सुखम् अनुभविष्यति। अत्र व्यवहारः इत्युक्ते वाणिज्यं यत्र कुत्रापि धनस्य व्यवहारः च सम्यक् करणीयमेव तत्र पुनः दाक्षिण्यम् अनुभवति चेत् सः हानिं प्राप्नोति यदि संकोचं करोति। अतः यत्र सः संकोचं त्यजति सः एव सुखम् अनुभविष्यति। अतः वाणिज्यमेव स्नेह एव तत् पृथक् एतत् पृथक् तदनुगुणं व्यवहर्तव्यम् इति अत्र लिखितमस्ति। त्यक्ता लज्जा येन सः त्यक्तलज्जः बहुव्रीहिसमासः। अग्रिमम् धनानि जीवितं चैव परार्थे प्राज्ञ उत्सृजेत् सन्निमित्ते वरं त्यागो विनाशे नियते सति। सन्निमित्तम् इत्युक्ते उत्तम कारणनिमित्तम् इति सत् निमित्तम् इति यथा सत् जनः सज्जनः तथैव सत् निमित्तम् इति। तत्र धनानि जीवितं च परार्थे प्राज्ञः नाम पण्डितः परार्थे अन्येषां निमित्तमेव। अत्र अस्मिन् श्लोके परः इत्युक्ते अन्यः एवं ह्यः अपि उक्तं मया परः इत्युक्ते शत्रुः श्रेष्ठम् अन्यः इत्यादयः अर्थाः भवन्ति। तथा अन्येषां निमित्तमेव उत्सृजेत् कुर्यात् इत्यपि अत्र कुर्यात् इति लिखितमस्ति कुर्यात् इत्यपि अर्थः भवति त्यक्तव्यं त्यजेत्। यतः यः कश्चन प्राज्ञः नाम पण्डितः सः धनानि धनम् अथवा जीवितं तस्य प्राणाः तस्य लैफ् इति वदामः एतद् किमर्थम् अन्येषां निमित्तमेव उत्सृजेत् त्यजेत्। यथा प्राणान् उत्सृष्टवान् प्राणान् त्यक्तवान् इत्यर्थे प्राणान् उत्सृजति इति वदन्ति एवं जीवितं त्यक्तव्यम् उत्सृजेत् त्यक्तव्यं। सन्निमित्ते वरं त्यागः विनाशे नियते सि। विनाशे सन्निहिते आपत्काले सन्निहिते सति उत्पन्ने सति उत्तमकारणनिमित्तं धनस्य जीवनस्य च त्यागः एव
वरम्। अतः आपत्कालस्थितिः इति वदामः, तदा एतदेव वरं। वरं नाम श्रेष्ठम् उत्तमम् इति। धनिकः श्रोत्रियो राजा नदी वैद्यश्च पञ्चमः। पञ्च यत्र न विद्यन्ते तत्र वासं न कारयेत्, न तत्र दिवसं वसेत् इत्यपि पाठान्तरमस्ति। पञ्च यत्र न विद्यन्ते न तत्र दिवसं वसेत् इत्यपि अस्ति श्लोकः। अत्र तु एवमस्ति, एवमेव पठामः। धनिकः श्रोत्रियः राजा नदी वैद्यः, एवं पञ्चमः वैद्यः इति। तत्र पञ्चमः इति विशेषणमस्ति, तद् फिफ्त् इति पञ्चमः इति। एवं पञ्च यत्र न विद्यन्ते, एते पञ्च यत्र न सन्ति। धनिकः श्रोत्रियः वेदज्ञः महाराजः नदी वैद्यः च यत्र न भवन्ति तत्र वासः न करणीयः। अतः एते पञ्च भवेयुरेव। इदानीम् अस्माकं महानगरेषु नदी कुत्र अस्ति इत्युक्ते कुत्रचित् अस्ति नदी, ततः कावेरी नदी वा अन्या काचित् नदी वा ततः जलम् आगच्छति इति वयं तु तथा। अन्यथा पूर्वं प्राचीनकाले ग्रामेषु अत एव तत्र नदी इति लिखितमस्ति। अस्माकं पार्श्वे एव नदी न प्रवहति, नदी जलम् आगच्छति। वैद्यः तु इदानीं सुपरिचितः, नाम अत्यन्तं सरलतया लभ्यः भवति। सर्वे चिकित्सालयाः हस्तलभ्याः समीपे एव भवन्ति। अतः यत्र एते पञ्च न विद्यन्ते तत्र वासः न कर्तव्यः। धर्म एव हतो हन्ति धर्मो रक्षति रक्षितः, तस्मात् धर्मो न हन्तव्यः मानो धर्मो हतो वधीत्। एतद्विषये विस्तरेण विवरणं कृतं मया पूर्वं विवरणसमये। अत्र हन्ति इत्युक्ते मारयति। यः धर्मस्य हननं करोति तमेव धर्मः नाशयति इति। अतः धर्म एव हतो हन्ति इति एवम् अत्र भावार्थे पश्यामः। यः धर्मं नाशयति तं जनं धर्मः एव हरिष्यति, यः धर्मस्य रक्षणं करोति तं धर्मः एव रक्षति। अतः वयं वदामः, अस्माकं पूर्वजाः वदन्ति, अस्माकं सुकृतम् अथवा पुण्यकार्यमेव अस्मान् रक्षति इति। एतत् सर्वं पुण्यकार्यस्यैव धर्म इति अनेन अत्र प्रतिपाद्यते। अतः धर्मस्य नाशः न कर्तव्यः। अस्माभिः हतः धर्मः अस्मानेव न हन्यात्, अस्माकं नाशं न कुर्यात् धर्मः इति तत्र अर्थः। अतः मानो धर्मः हतो वधीत् इति 40तमः तत्र श्लोकः उक्तः अस्ति। अतः वयं धर्मस्य रक्षणं कुर्याम। विषये सर्वं महाभारते बहु आगच्छति। अत्र एकवारम् अहं कृपया एकक्षणम् एतद् दृश्यते खलु भगिनी स्लैड्? आं भगिनी दृश्यते। अस्तु, तद् एक फैल् अन्यत्र आसीत्, 41 श्लोकतः भिन्न फैल् आसीत्, अतः अन्यद् उद्घाटितवती। अस्तु, एवम् इदानीम् 41तमं श्लोकं पश्यामः। धृतिक्षमादमोस्तेयं शौचमिन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणम्। एवं धर्मविषयाः आगताः। पूर्वतन श्लोकेऽपि धर्मविषयः उक्तः अस्ति। कदाचित् एतादृशमपि एवं किमपि सामान्य प्रश्नाः भवितुम् अर्हन्ति। एकश्लोकं दत्वा अत्र कः विषयः उक्तः अस्ति इति भवितुम् अर्हति इति एवम्। अस्तु, धृतिः क्षमा दमः अस्तेयम्। पश्यन्तु, धृतिः क्षमा दमः अस्तेयम्। अस्तेयं शौचम् इन्द्रियनिग्रहः धीः विद्या सत्यम् अक्रोधः
दशकं धर्मलक्षणम्। अत्र दशकम् इत्युक्ते दश इत्यर्थः। एतत् नाम पुण्यकार्याणि एवं भवितव्यं धर्मलक्षणम् इति एवम् उक्तमस्ति। सर्वाणि सरलपदानि सन्ति। अत्र किमपि केवलं 10 पदानि एव सन्ति, अतः वयम् अग्रे गच्छामः। धर्मलक्षणम् इति उच्यते। अग्रे गच्छामः। 24 न कश्चित् कस्यचित् मित्रं न कश्चित् कस्यचित् रिपुः व्यवहारेण जायन्ते मित्राणि रिपवस्तताम्। अस्माकं मित्रं वा शत्रुः वा बाल्यतः एव जननतः एव न उत्पद्यन्ते, न जायन्ते। तर्हि कदा जायन्ते, कदा भवन्ति इत्युक्ते क्रमशः अस्माकं व्यवहारतः। अस्माकं व्यवहारः वयं तेन सह तैः सह कथं व्यवहरामः इत्यवलम्ब्य शत्रुः वा मित्रत्वं वा शत्रुत्वं वा तत्र उत्पन्नं भवति, जायते सहजतया। अहितम् अप्रियं वदामः चेत् तदा सहजतया शत्रुत्वं भवति। अतः न कश्चित् आदितः एव आरम्भतः एव कोऽपि कस्यापि मित्रमपि न शत्रुः अपि न। क्रमशः व्यवहारेण जायन्ते। अस्माकं व्यवहारः यथा भवति तदनुगुणं शत्रवः मित्राणि च भवन्ति इति अस्मिन् श्लोके अस्ति। स्वभावतः एव नाम कारणं विना कोऽपि कस्यचित् मित्रं न भवति, कोऽपि कस्यचित् शत्रुः अपि न भवति। परस्परं व्यवहारेण मित्राणि शत्रवः च भवन्ति। अत्र शत्रुः इत्यस्य रिपुः इति पदमस्ति। कस्यचित् रिपुः, रिपुः उकारान्त पुल्लिङ्गः, रिपुः रिपवः इति अस्ति। अग्रे गच्छामः। न च विद्यासमो बन्धुर्न मुक्ते परमागतिः न वैराग्यात् परं भाग्यं नास्ति त्यागसमं सुखम्। अत्र किं किम् अस्ति? विद्यासमः बन्धुः न, मुक्तेः परमागतिः, वैराग्यात् परं भाग्यं, त्यागसमं सुखम्। एवं अत्र एव अतएव विद्याबन्धुजनो विदेशगमने इति श्लोकेऽपि विद्यायाः विषये बहुत्र उच्यते एव। अतः विद्यासमः, विद्यातुल्यः, तत्सदृशः कोऽपि अन्यः बन्धुः नास्ति। मुक्तिः एव परमागतिः। वैराग्यात् परं भाग्यं। भाग्यं नाम इदानीं तु सर्वकारेण भिन्न भिन्न भाग्यम्, अन्नभाग्यं, गृहलक्ष्मीभाग्यं, धनभाग्यं सर्वं भवति, किन्तु अत्र वैराग्यमेव श्रेष्ठं भाग्यं। विरक्तिः कुत्रापि तस्य अटैच्मेण्ट्, मोहः इति वदामः, तद् नास्ति चेत् अत्यन्तं भाग्यं। किमपि आवश्यकमिति इच्छा एव न भवति। एवं त्यागसमं सुखं। सर्वं त्यजामः चेत् महत् सुखं। यदा आवश्यकमिति इच्छा भवति तदा एव सुखं न भवति तत्र। अतः त्यागेन सुखं प्राप्यते, त्यागसदृशं सुखं न विद्यते इति उक्तम् अस्ति। नापृष्टः कस्यचित् ब्रूयात् न चान्यायेन पृच्छतः, न चान्यायेन पृच्छतः जानन्नपि हि मेधावी जडवल्लोक आचरेत्। मेधावी इत्युक्ते बुद्धिमान्, मेधा बुद्धिः। एतद् सम्यक् निरूपितमासीत्। कोऽपि अस्माकं समीपे न पृच्छति चेत् अस्माभिः किमपि न वक्तव्यं। तत्र नापृष्टः कस्यचित् ब्रूयात् न चान्यायेन पृच्छतः। कोऽपि यदि न पृच्छति तर्हि न वक्तव्यं। कश्चन सन्दर्भः अस्माकम् अभिप्रायः तत्र वक्तव्यः वा न वा इत्युक्ते ते पृच्छन्ति चेदेव वक्तव्यं। वृथा अस्माभिरेव गत्वा तत्र अन्तः तेषां मध्ये प्रविश्य किमपि न वक्तव्यं। प्रश्नं विना न वक्तव्यं। गौरवमपि नास्ति तदा। अन्यायेन यः पृच्छति तत्रापि न वक्तव्यं। कुत्रचित् न्यायालये हैकोर्ट् मध्ये किमपि केस् चलति इति चिन्तयतु। अत्र असत्यं किमपि साक्षी वक्तव्यं, विट्नेस् तत्र किमपि, तादृशमपि तत् अन्यायं। तादृशमपि न वक्तव्यम्। एवं न पृष्टं चेत् न वक्तव्यं। यः कोऽपि विषयः स्यात्, अन्यायविषये यत् पृच्छति तदपि न वक्तव्यं। बुद्धिमान् जनः किं कुर्यात् तर्हि इत्युक्ते यद्यपि सः विषयं बहु जानाति, अजानन् इव व्यवहरेत्। तदा एव तस्य गौरवं, तदेव तस्य सौजन्यम्। एवम् अस्माभिः व्यवहर्तव्यम्। अतः एव जडवल्लोक इव आचरेत्। किमपि
यथा जाड्यं स एवं मौनं तिष्ठति तद्वत् तेन आचरणीयं मेधाविना। मेधाविन् शब्दः नकारान्तः पुल्लिङ्गः, मेधावी मेधाविनौ मेधाविनः। यद्यपि तस्य बहुज्ञानमस्ति, महती बुद्धिः अस्ति, बुद्धिमान्, तथापि किमपि न वक्तव्यं, न वदेत् सः। नास्ति विद्या समं चक्षुः, नास्ति सत्य समं तपः, नास्ति राग समं दुःखं, नास्ति त्याग समं सुखम्। अत्रापि पुनः विद्यायाः विषये अस्ति एव, किन्तु अन्यान्य विषयाः अपि अत्र सन्ति। अत्र विद्यासदृशं नेत्रं नास्ति, चक्षुः इत्युक्ते चक्षुः, चक्षुषूचि, चक्षुषी, चक्षूंषि नपुंसकलिङ्गम्, अतः चक्षुषा इति भवति तृतीया एकवचनं। विद्यासदृशं नेत्रं नास्ति, सत्यतुल्यं सत्यसमम् इत्यर्थः, सदृशं। तपः नास्ति, सत्यमेव महत् तपः। यथा पुराणेषु वयं सत्यहरिश्चन्द्रः इति वयं तस्य कथां श्रुतवन्तः, महत् तपः एव सत्यकथनम्। अतः सत्यतुल्यं तपः नास्ति, सत्यस्य आचरणमेव महत् तपः। रागसदृशं दुःखम् अन्यत् नास्ति। रागः इत्युक्ते इच्छा इति, रतिः, इच्छा इति। इच्छा, कापि इच्छा भवति, तद् न प्राप्यते, अतः दुःखं भवति। अतः रागसमं दुःखम् अन्यत् नास्ति। एवम् इच्छा एव सर्वस्य दुःखस्य मूलं। त्यागसमं सुखं नास्ति। पूर्वतनश्लोकेऽपि तत्र आगतं कुत्रचित् त्यागमेव सुखम् इति, तथैव अत्रापि अस्ति। त्यागेन महत् सुखं प्राप्यते। इच्छा दुःखस्य मूलं भवति, त्यागः सुखस्य कारणं भवति, निमित्तम् एवम्। नास्ति स्त्रीणां पृथग् यज्ञो न व्रतं नाप्युपोषणं, पतिं शुश्रूषते येन तेन स्वर्गे महीयते। नार्याः अथवा स्त्रीणां, बहुवचनमस्ति, स्त्रीणां पृथक् अन्यः कश्चन यज्ञः इति नास्ति। यज्ञः यागः इत्यादिकं क्रियते खलु, एवं पुण्यसम्पादनया, तादृशं किमपि नास्ति। तर्हि सा कथं पुण्यं प्राप्नोति इत्युक्ते पतिं शुश्रूषते। या स्त्री पत्युः शुश्रूषां सेवां करोति, सा स्वर्गे लोके महीयते, महत् स्थानं प्राप्नोति। इदानीं पुनरपि प्रश्नः स्त्रीणां, किमर्थं पत्युः शुश्रूषा, पतिः एव पत्न्याः शुश्रूषां करोतु इति। इदानीं समानकालः, समान अधिकारः इति, एवं कालः परिवर्तितः। नास्ति स्त्रीणां पृथग् यज्ञः, न व्रतं नापि उपोषणम्। उपोषणं नाम उपवासः, उपवासव्रतं वा अन्यत् किमपि व्रतं वा इति नावश्यकं। पतिं शुश्रूषते चेत् अलम्। पतिं शुश्रूषते येन, येन इत्युक्ते अत्र यद्यपि स्त्रीणां विषये अस्ति, परन्तु येन इति पुल्लिङ्गपदमस्ति। येन जनेन, जनः चेत् सः स्त्री वा भवतु पुरुषः वा भवतु, अयं जनः, अयं जनः। इदानीं स्त्री अस्ति चेदपि अयं जनः इति वक्तुं शक्यते, तत् पुल्लिङ्गम् अस्ति, अतः जनः, अयं जनः इति वक्तुम्। अत एव अत्र येन इत्युक्तं। येन इत्युक्ते कथं तद् पुल्लिङ्गम् अस्ति इति प्रश्नः उदेति, स्त्री खलु इति। येन जनेन इत्यर्थः इति एकः। येन क्रमेण इति द्वितीयः अर्थः। वयं कथमपि अत्र येन इत्यस्य अर्थं श्लोके तु न लिखितं। येन इत्यस्य जनेन वा क्रमेण वा इति श्लोके न लिखितम्। अतः वयम् एवमपि निरूपयितुं शक्नुमः, एवमपि अन्वयं कर्तुं शक्नुमः। येन जनेन, येन क्रमेण। येन क्रमेण सा शुश्रूषां करोति, तेन स्वर्गे महीयते। अत्र तु येन क्रमेण इति अस्ति, लिखितमस्ति, येन क्रमेण। जनेन इत्यपि वक्तुं शक्यते। सा पतिं शुश्रूषते, तन्नाम शुश्रूषा इत्युक्ते सेवा एव, कथमपि भवतु क्रमः तत्र। अतएव सा स्वर्गं प्राप्नोति। स्वर्गं प्राप्तुम् अन्येपि मार्गाः स्युः, किन्तु तत्र विशिष्य नारीणाम् एवम् उक्तमस्ति। तेनैव सा स्वर्गलोके महत्स्थानं प्राप्स्यति। नित्यं स्नात्वा शुचिः कुर्यात्,
देवर्षि पितृतर्पणं देवताभ्यर्चनं चैव समिदाधानमेव च। आधानम् इत्युक्ते आहरणम् इत्यपि अर्थः अस्ति, स्थापनम् इत्यपि अर्थः अस्ति। तत्र पूर्वमपि उक्तम् आसीत् मया, समित् इत्यत्र दोषः अभवत्। समिध इति तत्र महाप्राण अस्ति, अल्पप्राण भवितव्यं, तत्र समिध इति समिद इति भवितव्यम्। अस्तु, कृपया भवन्तः परिष्कारमेव पठन्तु। प्रतिदिनं स्नानं कृत्वा शुचिः भूत्वा देवस्य ऋषेः पितॄणां च तर्पणं करणीयं। समिधः, अत्रापि समिधः इति अस्ति, आहरणं च करणीयम् इति। अग्रे गच्छामः। पठतो नास्ति मूर्खत्वं, जपतो नास्ति पातकं, जाग्रतस्तु भयं नास्ति, कलहो नास्ति मौनिनः। मौनिनः कलहो नास्ति, न भयं चास्ति जागृतः इत्यपि उत्तरार्धस्य पाठान्तरम् अस्ति कुत्रचित् श्लोके। सा एव अर्थः, तदेव विपरीतं किञ्चित् रिवर्स् अस्ति। तानि एव वाक्यानि पूर्वापरं विपरीतमस्ति। पठतः मूर्खत्वं नास्ति, यः सदा पठति नाम अध्ययनं करोति तस्य मूर्खता अपगच्छति, सः बुद्धिमान् भवति इत्यर्थः। जपतः, यः जपं करोति तस्य पातकं नाम पापं न भवति। जाग्रतः तु भयं नास्ति, यः जाग्रतः इत्युक्ते अत्र निद्राम् अकृत्वा तिष्ठति इति नार्थः। सदा यद्वयम् अलर्ट् इति वदामः, जागरूकता इति, सर्वेषु विषयेषु तस्य भीतिः न भवति। अपि च मौनिनः कलहः नास्ति। यत्र वदामः चेत् खलु कलहस्य अवसरः अवकाशः भवति, तत्र मौनम् एव तिष्ठामः चेत् सः पुरतः विद्यमानः कियत् पर्यन्तं वा भाषेत, कियत् कालम्, अर्धघण्टा 1 घण्टा अनन्तरं सः मौनं स्थित्वा ततः निर्गच्छति। अतः मौनिनः कलहः नास्ति। यः सदा अध्ययनं करोति सः मूर्खः न भवति, सदा भगवतः जपं करोति सः पापेन लिप्तः न भवति। यः सदा जागर्ति, सर्वविषयेषु जागरूकता भवति, तस्य भीतिः नास्ति। यः वादविवादावसरे अपि मौनं तिष्ठति तस्य कलहः न भवति। वयं मौनं न तिष्ठामः, अत एव कलहः भवति। पंडिते च गुणाः सर्वे, मूर्खे दोषा हि केवलम्, तस्मात् मूर्खसहस्रेभ्यः प्राज्ञ एको विशिष्यते। अत्रापि प्राज्ञत्वं विद्यायाः विषये अथवा पण्डितस्य विषये अत्र निरूपितमस्ति। पण्डितेव सर्वे गुणाः सन्ति। पण्डितः इत्यतः एव तस्मिन् गुणाः सन्ति। कथं व्यवहर्तव्यं, किं करणीयं, किं न करणीयं, किं कर्तव्यं, किं न कर्तव्यम् इति सः जानाति। अतः ते सर्वे तस्य गुणाः एव। मूर्खः इत्यतः सः अज्ञानी इत्यतः सः न जानाति, अत एव तस्मिन् दोषाः भवन्ति। पंडिते सर्वे गुणाः भवन्ति, मूर्खे सर्वे दोषाः भवन्ति। अतः सहस्रं मूर्खाः सन्ति चेदपि प्रयोजनं नास्ति, एकः पण्डितः अस्ति चेदपि अलं पर्याप्तम्। अतः मूर्खसहस्रेभ्यः प्राज्ञः, एकः पण्डितः विशिष्यते, विशिष्टं स्थानं प्राप्नोति। अतः अत्र जनबलं न अन्वेति, तत्र अत्र बुद्धिबलमेव। अतः यस्य प्राज्ञत्वम् अस्ति, यस्य बुद्धिमत्ता अस्ति, सः तत्र विशिष्यते, वैशिष्ट्यं प्राप्नोति इति। पंडितः सर्वगुणविशिष्टः भवति, मूर्खः बहुभिः दोषयुक्तः भवति। अतः सहस्रस्य मूर्खाणां मध्येपि एकः पण्डितः सः विशिष्टः भवति। सद्गुणस्य वैशिष्ट्यम् अत्र निरूपितं, न तु संख्याबाहुल्यम्। एवं अग्रे पयप्पानं भुजङ्गानां केवलं विषवर्धनम्, उपदेशो हि मूर्खाणां प्रकोपाय न शान्तये। एवं पयप्पानं, पयः इत्युक्ते दुग्धं, क्षीरं, पयः इत्युक्ते जलम् इत्यपि अर्थः अस्ति। अत्र पयप्पानं भुजङ्गानां, भुजङ्गः इत्युक्ते सर्पः, भुजाभ्यां गच्छति सः भुजङ्गः। तथैव उरगः, उरसा गच्छति इति उरगः। भुजङ्गः, भुजङ्गः स किं करोति, विषमेव वमति। अतः विषवर्धनं, पयप्पानां भुजङ्गानां, सर्पेभ्यः विषं, क्षम्यतां, क्षीरं दत्तं चेदपि तद् विषमेव ददाति। तथैव
उपदेशो हि मूर्खाणां प्रकोपाय न शान्तये। मूर्खेभ्यः उपदेशं कुर्मः, एवं न करोतु, एवं चिन्तयतु, एवं न चिन्तयतु इति यदि वयं वदामः हितवचनानि, सः शान्तः न भवति, अपि तु पुनरपि तस्य कोपः वर्धते। यतः सः मूर्खः न अवगच्छति किम् अस्ति, कः विषयः, किं वदन्तः सन्ति, किं समीचीनं, किम् असमीचीनम् इति सः अवगन्तुं न प्रभवति, समर्थः न भवति। न प्रभवति इत्युक्ते समर्थः न भवति, अतः अनवगमनात् इत्येव सः मूर्खः। तदर्थं तस्य कोपः एव भवति, शान्तिः न भवति। यथा सर्पः, सर्पः यथा विषमेव वदति, दुग्धं दीयते चेदपि तथैव मूर्खाः, मूर्खाणाम् उपदेशः न करणीयः इति अत्र निरूपणम्। अतः यः सज्जनः चेत्, पण्डितश्चेत्, बुद्धिमान् चेत् सः मूर्खम् उद्दिश्य उपदेशं न कुर्यात् इति अत्र तात्पर्यम्। सर्पं क्षीरं पाययामः चेत्, अत्र सर्पं क्षीरं पाययामः इति विषयः कदाचित् बहु जनाः जानीयुः। अत्र द्विकर्मक इति वयं वदामः। क्षीरं पाययामः कस्मै इत्युक्ते सर्पाय, परन्तु अत्र सर्पं क्षीरम् इति उभयत्रापि द्वितीया विभक्तिः अस्ति, एतद् विकर्मकम् इति उच्यते। अस्तु, एतद्विषये कदाचित् परीक्षायां तु न भवति, सकर्मक अकर्मक द्विकर्मक इत्यादि चेदपि सः विषमेव त्यजति। तद्वत् मूर्खाणाम् उपदेशेन शान्तिः न भवति, अपि तु प्रकोपः एव भवति अथवा वर्धते, तस्य कोपः वर्धते। तम् अवगमयितुं वयं न शक्नुमः। परदारान् परद्रव्यं परीवादं परस्य च परिहासं गुरोस्थाने चापल्यं च विवर्जयेत्, विवर्जयेत् त्यजेत्। किं किं सः त्यजेत् इत्युक्ते परदारान् परद्रव्यं परीवादं परस्य च परिहासम्। एतद् सामान्यतः अस्मिन् श्लोके पर परि एवं बहुवारम् आगतम्, अतः एतादृशं सामान्यतः वयं यमक इति वदामः। अनुप्रास, तत्र पुनः पुनः तानि पदानि अथवा तानि तानि अक्षराणि आगच्छन्ति, सौन्दर्यं वर्धयति श्लोकस्य, सुभाषितस्य। तत्तु सः तु अयं विषयः नास्ति भवतां परीक्षार्थं, केवलं ज्ञानार्थमेव उक्तं मया। सर्वत्र परदारान् परद्रव्यं परिवादं परस्य परिहासम् एवमस्ति। एवञ्च परदाराः इत्युक्ते जानन्ति भवन्तः, पत्नी इत्यर्थः। द्रव्यं यत्किमपि सम्पत् स्यात्, परिवादः निन्दनं, परिवादः परीवादः उभयतापि अस्ति इति मया उक्तमासीत्। एवञ्च एतत् सर्वमपि त्यक्तव्यं। कुत्र? गुरोस्थाने, गुरोः सकाशात्। गुरोः स्थाने त्यक्तव्यं तर्हि अन्यत्र कर्तुं शक्यते वा इति प्रश्नः भवेत्। तत्र गुरोस्थाने विवर्जयेत्, तर्हि गुरोस्थानं न अन्यत्र यदा भवामः कर्तुं अन्यत्रापि न करणीयमे, सर्वमपि दोषावहः एव। अस्मिन् श्लोके तथा लिखितमस्ति, गुरोस्थाने एतद् विवर्जयेत्, विशेषेण वर्जयेत् अथवा वर्जयेत्, समानः एव अर्थः, वर्जयेत् इत्यपि अर्थः। श्लोकपूरणाय वि इति अक्षरम् आवश्यकं, तत्र सौन्दर्यं वर्धते, विवर्जयेत्, तेन त्यक्तव्यम्। अन्यस्य भार्याम्, अन्यस्य सम्पत्तिम्, अन्यस्य निन्दनं, गुरुविषये परिहासं, चपलतां चाञ्चल्यं च त्यक्तव्यं, त्यजेत् इति अर्थः। 250तमः श्लोकः। परोपकरणं येषां जागर्ति हृदये सतां नश्यन्ति विपदस्तेषां सम्पदस्युः पदे पदे। येषां जनानां, येषां सतां जनानां, येषां सज्जनानां जनानां हृदये तेषां परोपकारभावः एव सदा जागर्ति, सदा जागरणं प्राप्नोति, सदा तदेव चिन्तयन्ति परोपकारमेव। तेषां विपदः नश्यन्ति, विपदः न आगच्छन्ति, निवारिताः भवन्ति। सम्पदः पदे पदे, प्रतिपदं सम्पदः भवन्ति। अतः परोपकारः कर्तव्यः इति अस्य श्लोकस्य तात्पर्यम्। यदि वयं सम्पद इच्छामः तर्हि अस्माभिः परोपकारः कर्तव्यः। यदि न क्रियते विपदः आयान्ति, विपद्ग्रस्ताः भवामः वयम् इति तत्र। सताम् इत्युक्ते, सताम् इत्युक्ते उक्तमस्ति मया, सन् सन्तौ सन्तः इति षष्ठी विभक्तिः बहुवचनं।
सतामिति सज्जनानाम् इत्यर्थः। येषां सत्पुरुषाणां हृदये परोपकारभावः सदा भवति तेषां कष्टानि नाशं प्राप्नुवन्ति। विपदः इत्युक्ते विपत् विपदौ विपदः, सम्पत् सम्पदौ सम्पदा। विपदः इत्युक्ते कष्टानि, प्रतिक्षणं तेषां सम्पदः वर्धन्ते, बहुवचनमस्ति। अग्रे गच्छामः। परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेत् तादृशं मित्रं विषकुम्भं पयोमुखम्। अत्रापि दुष्टनिन्दा एव उक्तमस्ति। यः परोक्षे कार्यं हन्ति, हन्ति इत्युक्ते एकवचनं, प्रत्यक्षं न परोक्षं, वयं वदामः इन्डैरेक्ट्लि डैरेक्ट्लि इति, प्रत्यक्षं परोक्षम् इति। परोक्षे कार्यं नाशयति अस्माकं, प्रत्यक्षे यदा अभिमुखं भवति, पुरतः भवति, अत्यन्तं प्रियं, मधुरम्, अत्यन्तं प्रियं, सुन्दरं भाषते, किन्तु तस्य भाषणश्रवणात् एषः तादृशः दुष्टः इति वयं ज्ञातुमपि न शक्नुमः। किन्तु अनन्तरं पृष्ठतः परोक्षे किं करोति सः? अस्माकं कार्यं नाशयति, विघ्नम् उत्पादयति। अतः परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनम्। इदानीन्तनदिनेषु सर्वकार्येषु वयम् एतादृशं सर्वत्र, सर्वकार्येषु न, बहुत्र समाजेऽपि द्रष्टुं शक्नुमः एतादृशान् जनान्। नाम एते सर्वे कदापि आसन् इत्येव, अत एव एतादृशश्लोकाः सृष्टाः सन्ति। प्रत्यक्षे प्रियवादिनं परोक्षे कार्यहन्तारं तादृशं मित्रं वर्जयेत्, त्यजेत्, त्यक्तव्यं। कथमिव इत्युक्ते एकम् उदाहरणं। विषकुम्भं पयोमुखं। विषकुम्भम्, एक कुम्भः अस्ति, घटः, तस्य पूर्णं विषम् अस्ति। उपरितनभागे एकं लेयर्, एक लघु तन्वी इति आच्छादनम् इति वदामः। तद् किमस्ति? पयः अस्ति। पयः नाम दुग्धं, क्षीरम्। उपरितनभागे क्षीरमेव दृश्यते, अधः गच्छति चेत् तत्र पूर्णं विषं भवति। अतः वर्जयेत् तादृशं मित्रं। कीदृशं मित्रं? पयोमुखं विषकुम्भं यथा अस्ति तादृशं मित्रं वर्जयेत्। तन्नाम यः प्रत्यक्षे पुरतः प्रियं वदति, प्रियं भाषते, पृष्ठतः परोक्षे कार्यं नाशयति, तादृशं, कार्यं हन्ति, तादृशं कार्यहन्तारं। हन्तारौ, हन्तारः, हन्तारम् इति द्वितीयाविभक्ति एकवचनं। हन्तृ शब्दः पितृ भ्रातृ शब्दवत् ऋकारान्तः पुल्लिङ्गः। एतत् सर्वमपि तस्यैव विशेषणं, प्रियवादिनम् इति। वादी, वादिनौ, वादिनः। एवञ्च यः परोक्षे कार्यं नाशयति, प्रत्यक्षं प्रियं वचनं च भाषते, तादृशं मित्रं दूरे स्थापनीयं। कथमिव इत्युक्ते दुग्धस्य आवरणयुक्तं विषकुम्भम् इव। पादपानां भयं वातात्, पद्मानां शिशिरात् भयं, पर्वतानां भयं वज्रात्, साधूनां दुर्जनात् भयं, केषां केषां कस्मात् भयं भवति। यदा भयम् इति, भयं, भीतिः इति पदप्रयोगः भवति, तदा यतः भयं भवति तस्य पदस्य पञ्चमी विभक्तिः भवति। अत एव अत्र पादपानां, पादपः इत्युक्ते वृक्षः, पादैः पिबति इति पादपः। पादपानां वातात् भयं, वातात् इति पञ्चमी। पद्मानां, कमलानां शिशिरात् भयं, तत्रापि पञ्चमी। पर्वतानां वज्रात् भयं, पर्वतविषये श्रुता श्राविता कथा। साधूनां दुर्जनात् भयं, दुष्टजनाः ये सन्ति तस्मात् भयम्। अतः यतः भीतिः, भीतिः इति स्त्रीलिङ्गं, भयम् इति नपुंसकलिङ्गं, तद्भवति, तस्य पञ्चमी विभक्तिः भवति। एवं वातात्, वायुकारणतः, वायुकारणतः पादपानां भयं, वृक्षाणां भयं। शिशिरकाले तत्र कमलानि क्लेशम् अनुभवन्ति, अत एव शिशिरात्। पद्मानि शीतकालात् भीतिम् अनुभवन्ति। पर्वताः वज्रायुधात् भीताः भवन्ति। साधवः नाम सज्जनाः दुर्जनात् भीतिम् अनुभवन्ति, भयम् अनुभवन्ति इति पञ्चमी विभक्तिः। एवं पादाभ्यां न स्पृशेदग्निं गुरुं ब्राह्मणमेव च, नैव गां च कुमारीं च, न वृद्धं न शिशुं तथा। अत्र के
पादाभ्यां न स्प्रष्टव्याः, पादाभ्यां स्पर्शः न करणीयः। अग्निः, गुरुः, ब्राह्मणः, गां, कुमारी, वृद्धः, शिशुः, एवं एते सर्वे पादाभ्यां न स्प्रष्टव्याः, स्पर्शः न कर्तव्यः। वह्निः, अग्निः इति अस्ति अत्र, अत्र वह्निः इति दत्तम्। अग्निं न स्पृशेत्, गुरुं न स्पृशेत्। अत एव वयं किमपि पुस्तकं वा अकस्मात् पादस्पर्शः जातः चेत् वयं तदा नमस्कारं कुर्मः, अज्ञानात् भवति इति। एवं गुरुं, ब्राह्मणम् एवं च धेनुं, गाम् इत्यस्य, गौः गावौ गावः, गां गावौ गाः इति एवं भवति। धेनुं, कुमारीं, वृद्धं, शिशुं च नैव स्पृशेत्। किन्तु वयं भूमिः अपि अस्माकं माता, अर्थमेव उच्यते भूमौ प्रतिदिनं चलामः, अन्या गतिः नास्ति, तत्रैव पादस्पर्शः करणीय एव। अत एव प्रातरुत्थाय तां भूमातरं वयं प्रार्थयामः, पादस्पर्शं क्षमस्व मे इति। अनन्तरम् अग्रे गच्छामः। 56 पानं दुर्जन संसर्गः, पत्या च विरहोटनं, स्वप्नोऽन्यगेहवासश्च, नारीणां दूषणानि 6। नारीणां दूषणानि एव उक्तवन्तः अत्र, पुरुषाणां दूषणानि नैव उक्तानि अत्र। अतः एवं बहुधा प्रश्नः भवति कदाचित्, किन्तु अस्तु। पानं दुर्जनसंसर्गः, पत्या च विरहः, अटनं, स्वप्नः, अन्यगेहवासः, गेह इत्युक्ते गृहं, गेहं गृहम्, अन्यगेहवासः, नारीणां 6 दूषणानि। संसर्गः इत्युक्ते सहवासः। एवं पानम् इत्युक्ते सुरापानम् इत्येव। यद्यपि वयं काफी पानं, जलपानं, क्षीरपानम् एवं भिन्नभिन्नपानीयानि भवन्ति, किन्तु सामान्यतः पानम् इति पदप्रयोगः सुरापानम् इत्यर्थेव रूढम् अभवत्। अतः सः पिबति, केवलं सः पिबति इत्युक्ते सुरां पिबति इत्येव अस्माकं बोधः भवति। काफीं पिबति, चायं पिबति चेत् तथैव स्पष्टतया वदामः, सः सदा सर्वदा सः पिबति इत्युक्ते तथैव बोधः भवति अस्माकम्, अत्र बोधः भवति। अतः सुरापानम् इत्येव तात्पर्यं। पानं नाम सुरापानं, दुर्जनसंसर्गः दुष्टानां सहवासः, पत्या विरहः पतितः दूरे स्थितिः, निर्निमित्तं कारणं विना अटनम्। अतः एवं कारणं विना स्त्रिया कुत्रचित् न गन्तव्यम् इत्येव। पुरुषः गन्तुं शक्नोति वा इति कदाचित् प्रश्नः भवति, तेनापि न गन्तव्यं वा न ज्ञायते, अत्र तु नैव उक्तवन्तः, तादृशश्लोकः न दृष्टः। अटनं स्यादपि कदाचित् अन्वेष्टव्यम्। एवं च स्वप्नः, स्वप्नस्तु भवति, किमर्थम् अत्र उक्तं न जानामि। अन्यस्मिन् गृहे वासः, स्त्री सा स्वगृहे एव निवसेत्, अन्यगृहे वासः अपि अत्र 6 दूषणेषु निन्दासु अन्तर्भवति। अन्यगृहे वासः न कर्तव्यः। एवं स्त्रीणां 6 दूषणानि दोषजनकानि भवन्ति। पित्रोर्नित्यं प्रियं कुर्यात्, आचार्यस्य च सर्वदा, तेष्वेव 3 तुष्टेषु तपः सर्वं समाप्यते। पित्रोः, पित्रोः इत्युक्ते मातापित्रोः इत्यर्थः। पित्रोः इति द्विवचनम् अस्ति। किमर्थं द्विवचनम् अस्ति इत्युक्ते माता च पिता च मातापितरौ इति द्विवचने उच्यते, अथवा पितरौ इत्यपि उच्यते, एकशेषः भवति तत्र। अतः पित्रोः इत्युक्ते मातापित्रोः, तत्र द्वौ स्तः, अपि च आचार्यः, एवं 3 सन्ति। एतेषां त्रयाणां सर्वदा, एते 3 सर्वदा तुष्टाः सन्तुष्टाः भवेयुः, तदेव पुण्यकार्यम्। अतः पित्रोः नित्यं प्रियं कुर्यात्। यः पुत्रः अस्ति सः पित्रोः, मातापित्रोः सर्वदा प्रियमेव कुर्यात्, अप्रियं न कुर्यात्। अपि च कस्य? आचार्यस्य। मातापित्रोः अनन्तरं तृतीयः आचार्यः, गुरुः। एवं आचार्यस्य च सर्वदा प्रियं कुर्यात्, पित्रोः आचार्यस्य च। एवं च 3 सन्ति। तेष्वेव, ते इत्युक्ते ते 3 इत्यर्थः। 3 तुष्टेषु, सत्सप्तमी प्रयोगः इति वदामः। यदा ते 3 तुष्टाः भवन्ति, तुष्टाः सन्तुष्टाः समानः अर्थः,
समिति उपसर्गः सन्तुष्टाः भवन्ति तेषु त्रिषु तुष्टेषु सर्वं तपः समाप्यते सर्वं तपः समाप्यते इत्युक्ते सर्वप्रकारकं तपः कृतम् इव अन्यत् किमपि तपः करणीयं नास्ति अन्यविध किमपि व्रतं वा तपः करणीयं नास्ति तर्हि एतद् अत्यन्तं सरलं पितरोः पित्रोः प्रिय कार्यस्य करणम् अपि च आचार्यस्य प्रियं यदस्ति तद् कृतं चेत् सर्वप्रकारेणापि तपः कृतमिव तन्नाम सः उत्तमां गतिं प्राप्नोति इत्यर्थः समाप्यते एवं कुर्यात् इत्युक्ते करणीयं नित्यं प्रियं कुर्यात् पुस्तकेषु च या विद्या परहस्तेषु यद्धनम् उत्पन्नेषु च कार्येषु न सा विद्या न तद्धनम् पुस्तके या विद्या भवति वस्तुतः सा विद्या मस्तके भवेत् पुस्तके या विद्या अस्ति सा मस्तके भवेत् तदा एव प्रयोजनम् अतः पुस्तके अस्ति चेत् प्रयोजनं नास्ति इति पुस्तकेषु या विद्या परहस्तेषु यद्धनं धनम् अस्माकं हस्ते एव भवेत् परहस्ते अस्ति चेत् प्रयोजनं नास्ति अस्माकं धनम् अतः उत्पन्नेषु च कार्येषु यदा कार्यकाले समुत्पन्ने इति कार्यकाले समुत्पन्ने इत्यपि कुत्रचित् पाठान्तरम् इति श्रूयते कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम् इति श्रुतम् उत्पन्नेषु च कार्येषु अत्र अस्ति यदा कार्ये सन्नीते सति यदा ग्रन्थस्य विषयाः आवश्यकाः प्रयोजनं नास्ति पुस्तके एव अस्ति अत्र नास्ति बुद्धौ चेत् प्रयोजनं नास्ति एवमेव धनमपि अन्यस्य हस्ते अस्ति हस्तलभ्यं नास्ति इति चेत् प्रयोजनं नास्ति एवमेव इदानीं वयं वित्तकोशे बैंक मध्ये डिपॉजिट स्थापयामः बहु सङ्गृह्य अस्माकं कष्टकाले भवतु इति जनाः एवं कुर्वन्ति किन्तु तदापि यदि तद् न प्राप्यते तर्हि प्रयोजनं नास्ति इति तत्र परहस्तेषु इत्युक्ते एवमपि तत् परहस्तं न बैंक मध्ये एतस्य हस्ते एव भवति किन्तु प्राप्तिः हस्तलभ्यं स्यात् इति तात्पर्यं तत्र तथा तदर्थं वित्तकोशस्य उदाहरणं दत्तं तत्तु अन्यस्य हस्ते न भवति अस्माकं हस्ते एव भवति किन्तु समये प्राप्तव्यं तथा चेदेव तस्य प्रयोजनम् इति अतः न सा विद्या न तद्धनं सा विद्या एव न तद्धनमेव न विद्या अस्ति कार्यकाले तस्य प्रयोजनं भवितव्यं नो चेत् प्रयोजनं नास्ति इति तात्पर्यम् कार्यकाले न किमपि प्रयोजनम् इति तात्पर्यम् अग्रे गच्छामः प्रविचार्योत्तरं देयं सहसा न वदेत् क्वचित् शत्रोरपि गुणाग्राह्या दोषास्त्याज्या गुरोरपि एतदेव इदानीं प्रायः गतपक्षे अथवा गतसप्ताहे अहं न जानामि कश्चन श्लोकः आसीत् सहसा विदधीत न क्रियाम् अविवेक परमापदां पदम् इति आसीत् तत्सदृशः एव अत्र श्लोकः अस्ति प्रविचार्य उत्तरं देयं सहसा न वदेत् क्वचित् तत्र सहसा विदधीत न क्रियामिति एवम् अत्र श्लोकः ग्रन्थस्थः प्रविचार्य सम्यक् विचार्य प्रकर्षेण विचार्य इति उत्तरं देयम् उत्तरं दातव्यं सहसा क्वचित् न वदेत् झटिति क्वचित् कुत्रापि न वक्तव्यं किमपि न वक्तव्यं किञ्चित् विचिन्त्य वक्तव्यं यतः वयं तत्र कदाचित् बहुधा किं वदामः मिस्अण्डर्स्टाण्डिङ्ग् इति वदामः अन्यथा चिन्तनमेव बहुधा भवति तेन किमपि भवति यद्वा तद्वा भविष्यति एव अनन्तरम् एवं शत्रोरपि गुणाः ग्राह्याः शत्रौ अपि उत्तमगुणाः ये सन्ति ते स्वीकरणीयाः दोषाः त्याज्याः गुरौ ये दोषाः सन्ति ते त्याज्याः त्यक्तव्याः सम्यक् परिशील्य विचिन्त्य उत्तरं दातव्यं वक्तव्यं कुत्रापि झटिति उत्तरं न वक्तव्यं कदाचित् वयं न चिन्तयामः किमपि वदामः साक्षात् परन्तु तस्य परिणामः कदाचित् बहु विपरीतं भवति एवम् अत एव कश्चन श्लोकः स्मर्यते जिह्वाग्रे बन्धनं प्राप्तं जिह्वाग्रे मरणं ध्रुवम् इति आगच्छति अत्र
लक्ष्मीर्वसति जिह्वाग्रे जिह्वाग्रे मित्रबान्धवाः जिह्वाग्रे बन्धनं प्राप्तं जिह्वाग्रे मरणं ध्रुवम् इति किञ्चन सुभाषितम्। एवं लक्ष्मीः अपि विलसति जिह्वायाः अग्रे, एवमेव मित्रबान्धवाः अपि अस्माकं वचनम् अनुसृत्य एव मित्रबान्धवाः समीपे तिष्ठन्ति वा अस्माभिः सह तिष्ठन्ति वा दूरं गच्छन्ति वा, यदि वयम् अन्यथा अपभाषणं कुर्मः ते दूरं गच्छन्ति। एवमेव जिह्वाग्रे बन्धनं प्राप्तम्, एवमेव कलहायमानौ ते तस्य बन्धनं कारागृहवासः अपि भवेत्, अन्ततो गत्वा मरणदण्डनमपि भवेत्। अतः जिह्वाग्रे मरणं ध्रुवमिति। एवम् एतत् सर्वमपि वचसः कथनकारणतः एव भवति। अतः विचार्य उत्तरं देयं, सम्यक् विचिन्त्य उत्तरं वक्तव्यं, देयम् इत्युक्ते दातव्यम् इति। अत्र तदीयाः उत्तमाः गुणाः एव अनुसरणीयाः। कस्य? शत्रोः। शत्रोरपि उत्तमाः गुणाः ग्राह्याः, गृहीतव्याः। दोषाः त्याज्या। मार्गदर्शकः गुरुः चेदपि तस्मिन् दोषाः त्यक्तव्याः। कदाचित् दोषाः भवितुम् अर्हन्ति, ते न स्वीकरणीयाः इति। एवमस्ति। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। तत् बहुवारं वारं वारम् उच्यते, तद् बहुवारम् आगतं च। प्रियवाक्यश्रवणेन प्रियवाक्यकथनेन च सर्वे जन्तवः तुष्यन्ति, सर्वे प्राणिनः, सर्वे जीविनः। वयं सर्वे जीविनः एव, जीवाः सन्ति अतः जीविनः, प्राणाः सन्ति अतः प्राणिनः। वयं पञ्चप्राणाः, प्राणाः सन्ति। एवं सर्वे जन्तवः, प्राणिनः, जन्तवः सर्वेपि तुष्यन्ति, सन्तोषम् अनुभवन्ति। वर्तमानकालः तुष्यति, तुष्यतः, तुष्यन्ति। केन? प्रियवाक्यप्रदानेन, प्रियवाक्यकथनेन, प्रियवचनश्रवणेन एतेन तुष्यन्ति। तस्मात् अतः तदेव वक्तव्यं। किं वक्तव्यं? प्रियवाक्यमेव वक्तव्यं। वचने का दरिद्रता। किं दारिद्र्यमस्ति? तदर्थं धनं तु दातव्यं नास्ति। अस्माकं धनं दद्मः चेत् अस्माकं लास् भवति, हानिः भवति, तत्तु दातव्यं नास्ति। अतः वचने किं दारिद्र्यं? किमर्थं? वक्तुं शक्नुमः किल प्रियं वचनम् इति प्रश्नः। वचने का दरिद्रता? दरिद्रता इति प्रश्नः। दारिद्र्यम् अथवा दरिद्रता। सर्वे प्राणिनः इष्टवाक्यस्य श्रवणात् सन्तोषम् अनुभवन्ति। अप्रियं वचनं कोऽपि न इच्छति। अतः प्रियाणि वचनानि एव वक्तव्यानि। वचने किं दारिद्र्यम्? इवन् कश्चन शिशुः अपि वयं तं लालयामः चेदेव स शिशुः समीपे आगच्छति। वयं किमपि तर्जयामः, कोपेन किमपि वदामः, अस्माकं समीपमपि न आयाति। तस्यापि ज्ञानं भवति, कः प्रियं वदति, कः किं करोति इति। न केवलं तत्र आहारदानं, प्रियवचनं ते अस्माकं व्यवहारेण शिशवः अवगच्छन्ति। ये च भाषितुं न शक्नुवन्ति, इतोपि भाषणसामर्थ्यं नागतं, तादृशाः शिशवः अपि अवगच्छन्ति। अतः प्रियमेव व्यवहर्तव्यं, प्रियाणि वचनानि एव वक्तव्यानि। वचने किं दारिद्र्यं? किन्तु एतद् वचने दारिद्र्यं बहुधा भवति। एतद् समाजे बहुधा वयं पश्यामः। कदाचित् सम्यक् अस्ति विषयः चेदपि ते वक्तुं न इच्छन्ति, कारणम् अस्माभिः सन्तोषः न अनुभोक्तव्यः इति बहुधा वयं पश्यामः। वक्तुं शक्यं चेदपि न वदन्ति। अतः ततः किं वयं निरीक्षां कुर्मः चेत् किल अस्माकं दुःखं निरीक्षा एव न क्रियते। अतः यस्य त्यागसमं सुखं नास्ति इति पूर्वतन श्लोके उक्तम्। अस्तु, ते न वदन्ति वा? न वदन्तु, नाम तेन अस्माकं किं नश्यति? अस्माकं तु गुणाः सन्ति एव, वयं सम्यक् स्मः चेत्। अतः तदर्थं बहु चिन्तनीयं, चिन्ता करणीया नास्ति। ते न उक्तवन्तः प्रियम् अस्ति चेदपि इति वक्तव्यं नास्ति। एवं च अद्य अग्रिमकक्ष्यां कुर्मः। अहं चिन्तयामि प्रायः नवरात्रकारणतः वा न जानामि, केचन न्यूनाः सन्ति तु अग्रे कक्षाद्वये एतद् पुनः स्मारणं समाप्यते। कृपया किमपि अस्ति चेत् नोट् कृत्वा स्थापयन्तु, अग्रे पृच्छन्तु। अद्य वयं समापयामः। पूर्णिमा न, पद्मिनी प्रायः गतवती सा।
अस्तु, सर्वेभ्यः नमस्कारः, मिलामः, धन्यवादः।